रुद्राष्टाध्यायी अष्टमो अध्याय। अष्टम अध्याय नमक चमक के अंतर्गत आता है। चमक नमक जो पाठ है, नमक के बाद जो चमक आता है, चा में मतलब इसमें होता है सब कुछ। तो चमक नाम अध्याय का आज हम वाचन करेंगे। हरि ओम। वाजश्च मे प्रसुवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे कतृश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे अपानश्च मे व्यानश्च मे यशुश्च मे चित्तञ्च मा आधीतञ्च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च मा आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अंगानि च मे स्तीनि च मे परुगुंखी च मे शरीराणि च मे आयुश्च मे जरा च मे यज्ञेन कल्पन्ताम् ज्येष्ठं च मा आधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे अम्भश्च मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे वर्खिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सुक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ताम् ऋतं च मे अमृतं च मे अयक्षं च मे अनामयश्च मे जीवातुश्च मे दीर्घायुत्तं च मे अन्मित्रं च मे अभयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे यज्ञेन कल्पन्ताम् यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे शूश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे यज्ञेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सोमनसश्च मे भागश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वशीयश्च मे यशश्च मे यज्ञेन कल्पन्ताम् ऊर्क च मे सुनीता च मे पयश्च मे रसश्च मे घृतं च मे मधु मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे औद्भिदं च मे यज्ञेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे अक्षितं च मे अन्नं च मे अक्षुच्च मे यज्ञेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपथ्यं च मे रिद्धं च मे रिद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुगनाश्च मे खल्वाश्च मे प्रियंगवश्च मे अड़वश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मशूराश्च मे यज्ञेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरियश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे अयश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे यज्ञेन कल्पन्ताम् अग्निश्च मे यापश्च मे विरुधश्च मे औषधयश्च मे कृष्टपच्याश्च मे अकृष्टपश्चाश्च मे ग्राम्याश्च मे पशो आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मा इन्द्रश्च मे सरस्वती च मा इन्द्रश्च मे पूखा च मा इन्द्रश्च मे बृहस्पतिश्च मा इन्द्रश्च मे यज्ञेन कल्पन्ताम्
मित्रस्य मे इन्द्रस्य मे वरुणस्य मा इन्द्रस्य मे धाता च मा इन्द्रस्य मे त्वष्टा च मा इन्द्रस्य मे मरुतस्य मे इन्द्रस्य मे विश्वा च मे देवा इन्द्रस्य मे यज्ञेन कल्पन्ताम् पृथिवी च मा इन्द्रस्य मे अन्तरिक्षं च मा इन्द्रस्य मे द्यौश्च मा इन्द्रस्य मे शामस्य मा इन्द्रस्य मे नक्षत्राणि च मा इन्द्रस्य मे दिशश्च मा इन्द्रस्य मे यज्ञेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे अदाभ्यश्च मे अधिपतिश्च मे उपागुंसुश्च मे अन्तर्जामश्च मे ऐन्द्रवायस्य मे मैत्रावरुणस्य मे आश्विनस्य मे प्रस्थानस्य मे शुक्रस्य मे मन्थी च मे यज्ञेन कल्पन्ताम् आग्रयणस्य मे वैश्वदेवस्य मे ध्रुवस्य मे वैश्वानरस्य मे ऐन्द्राग्नस्य मे महावैश्वदेवस्य मे मरुत्वतीयास्य मे निष्केवलस्य मे सावित्रस्य मे सारस्वतस्य मे पात्नीव्रतस्य मे हार्योजनस्य मे यज्ञेन कल्पन्ताम् शुचस्य मे चमसास्य मे वायव्यानि च मे द्रोणकलशस्य मे ग्रावाणस्य मे अधिखवणे च मे पूतभृचं च मे आधवानीयस्य मे वेदिस्य मे बर्हिस्य मे अवभृतस्य मे स्वागाराश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे घर्मस्य मे अर्कस्य मे सूर्यस्य मे प्राणस्य मे अश्वमेधस्य मे पृथिवी च मे अदितिश्च मे दितिश्च मे द्यौश्च मे अङ्गुलयः सक्वरयो दिशस्य मे यज्ञेन कल्पन्ताम् व्रतं च मा ऋतवस्य मे तपस्य मे संवरस्य मे अहोरात्रे उर्वष्टिवे बृहद्रथन्तरे च मे यज्ञेन कल्पन्ताम् एका च मे त्रिशस्य मे त्रिशस्य मे पंच मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश मे एकादश मे त्रयोदश मे त्रयोदश मे पंचदश मे पंचदश मे सप्तदश च मे सप्तदश मे नवदश मे नवदश मे एकविंशतिश्च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे यज्ञेन कल्पन्ताम् चतुष्श्च मे अष्टौ च मे अष्टौ च मे द्वादश मे द्वादश मे षोडश मे षोडश मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे खट्त्रिंशच्च मे खट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे यज्ञेन कल्पन्ताम् त्रयविश्च मे त्रयवी च मे दित्यवाठ च मे दित्योहि च मे पंचाविश्च मे पंचावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाठ च मे तुर्यौहि च मे यज्ञेन कल्पन्ताम् खष्टवाच्च मे खष्टौहि च मे उक्षा च मे वसा च मे ऋषभश्च मे वेहच्च मे अण्डवाश्च मे धेनुश्च मे यज्ञेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा अपिजाय स्वाहा कृतवे स्वाहा वशवे स्वाहा अर्पतये स्वाहा अग्ने स्वमुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनुगुंसिन अन्त्यायनाय स्वाहा अन्त्याय भवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयं ते राणमित्राय यन्तासि यमनूर्जे त्वा वृष्टये त्वा प्रजानां स्वाधिपत्याय
आयुर्यज्ञेन कल्पन्तां प्राणो यज्ञेन कल्पन्तां चक्षुर्यज्ञेन कल्पन्तां श्रोत्रं यज्ञेन कल्पन्तां वाग्यज्ञेन कल्पन्तां मनोयज्ञेन कल्पन्ताम् आत्मा यज्ञेन कल्पन्तां ब्रह्मा यज्ञेन कल्पन्तां ज्योतिर्यज्ञेन कल्पन्तां स्वरयज्ञेन कल्पन्तां पृष्ठं यज्ञेन कल्पन्तां यज्ञो यज्ञेन कल्पन्तां स्तोमश्च यजुश्च ऋक्षसां च बृहच्च रथन्तरं च स्वरदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वैट स्वाहा। हरिः ओम्। नमः पार्वतीपतये। हर हर महादेव।